पवमानसूक्त। ॐ सहस्राक्षं शतधारमूषिभिः पावनं कृतम्। तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतमन्तरिक्षं यस्मिन् वा पुरुषिश्रितः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूते द्यावा पृथिवी आपः पूताथो स्वः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूते अहोरात्रे दिशः पूता उत येन प्रदिशः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतौ सूर्याचन्द्रमसौ नक्षत्राणि भूतकृतः सह येन पुता तेन सहस्रधारेण पवमान पुनातु माम्। येन पूता वेदिरग्रयः परिधयः सह येन पूता तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतं बर्हिराज्यमथो हविर्येण पूतो यज्ञो वषट्कारो हुताहति तेन सहस्रधारेण पवमान पुनातु माम्। येन प्रीतौ व्रीह्यवौ याभ्यां यज्ञो अधिनिर्मितः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूता अश्वागावो अथो पूता जावयः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतर्चः सामानि यजुर्ब्राह्मणं सह येन पूतं तेन सहस्रधारेण पवमान पुनातु माम्। येन पूताथर्वाङ्गिरसो देवता सह येन पूता तेन सहस्रधारेण पवमान पुनातु माम्। येन पूता ऋतवो येनार्तवा येभ्यः संवत्सरो अधिनिर्मितः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूता वनस्पतयो वानस्पत्या ओषधयो वोरुध सह येन पूता तेन सहस्रधारेण पवमान पुनातु माम्। येन पता गन्धर्वाप्सरस सर्पपुण्यजनाः सह येन पूता तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतः प्रजापतिर्लोकं विश्वभूतं स्वराजभार तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतस्तनयित्नुरुपामुत्सः प्रजापतिः तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतं मृतं सत्यं तपोदीक्षां पूतयते तेन सहस्रधारेण पवमान पुनातु माम्। येन पूतमिदं सर्वयद्भूतं यच्च भाव्यं
सहस्त्रधारेण पवमानः पुनातु माम्। श्री स्वामी चरणार्पणमस्तु।